माणिक्यवीनामुपलालयन्तीं मदालसां मा मदालसाम् माहेन्द्रनीलद्युतिकोमलां मा यीं मातङ्गकन्यां मनसा स्मरामि चतुर्भुजे चन्द्रकलावतंसे कुचोन्नते कुङ्कुमरागसोने पुण्ड्रेक्षुपासां कुशपुष्पभानहस्ते नमस्ते जगदेकमातः मातामरकतस्या माता मा मातङ्गी कुर्यात् कटाक्षं कल्याणी कदम्बवनवासिनी जय मातङ्गतनये नीलोत्पलद्युते जय सङ्गीतरसिके लीलासुखप्रिये जयजननीसुधासमुद्रान्तरुद्धिन्मणिद्वीपसंरोढबिल्वाटवीमद्यकल्पद्रुमाकल्पकादम्बकान्तारवासप्रिये कृत्तिवासप्रिये सर्वलोकप्रिये सादरारब्धसङ्गीतसम्भावनासम्भ्रमालोल निशप्रगाबद्धचूलिसनादत्रिके सानुमद्पुत्रिके सेखरीभूतसीतांशुरेखा मयूखाबलीनग्धसुस्निग्धलीलालतश्रेणी शृङ्गारिते लोकसम्भाविते का कामलीलादनुस्सिन्हबभ्रूलता पुष्पसन्देहकृच्चारुघोरोचनापङ्केलीललामाभिरामे सुरामे रमे प्रोलसद्वालिका मुक्तिका श्रेणिकाचन्द्रिका मण्डलोद्वासिलावण्यगण्डस्थलन्यस्तकस्तूरिकापत्ररेखा समुद्भूतसौरभ्यसम्भ्रान्त भृङ्गाङ्गनागीतसान्द्रीभवन्मन्त्रतन्त्रीस्वरे सुस्वरे भास्वरे वल्लकीवादनप्रक्रियालोलतालीतला बद्धताटङ्कभूषाविशेषान्विते सिद्धसम्मान्विते दिव्यहालामधोद्वेलहेलालसक्षुक्षुरान्दोलनाश्रीसामाक्षप्तकर्णैकलीलोत्पले निर्मले पूरिताशेषलोकाभिवाञ्चापले श्रीपले स्वेदबिन्दुल्लसत्पाललावण्यनिःस्यन्दसन्दोहसन्देहकुत्सान्निकामौक्तिके सर्वमन्त्रात्मिके कालिके मुग्धमन्दस्मितोद्धारवक्त्रस्फुरतुङ्गकर्पूरताम्बूलखण्डोत्करे ज्ञानमुद्राकरे श्रीकरे कुन्दपुष्पद्युतिस्निग्धदन्तावलि निर्मलालोल कल्लोलसम्मेलन स्मेर सोनादरे चारुवीनादरे पक्वबिम्बाधरे सुललितनवयौवनारम्भचन्द्रोद्वयोद्वेल लावण्यदुग्धार्णवा बम्बुबिम्बोकहृत्कन्धरे सत्कलामन्दिरे मन्दरे दिव्यरत्नाप्रभा बन्धुरच्छन्नहाराधिभूषा समुद्योतमानाङ्गवन्द्याङ्गशोभे शुभे రత్నకేయూరీఠాపల్లవ్రౌలసద్జితే యోగి పూజితే విశ్వదిగ్మండలవ్యాప్తిమానిజ్య తేజస్ఫురత్కంకనా విభ్రమాలంకృతే సాధుభ సుకృతే వాసరారంభవేలా సముమానారవింద ప్రన్న పానిద్వే సంతతు అద్వే ದಿವ್ಯರತ್ನೋರ್ಮಿಧೀತ ಸ್ಥೋಮ ಸಂಧ್ಯಾನಂಗುಲಿ ಪಲ್ಲೋಧ್ಯಕೇಂದೂ ಪ್ರಭಾಮಂಡಲೇ ಸಲ್ಲುಥಾಕಂಡೆ ಚಿತ್ಪ್ರಭಾಮಂಡಲೇ ಪ್ರೋಸಲತ್ಕುಂಡಲೇ ತಾರಕರಾಜನೀಕಾರಾವಲಿಸ್ಮೆರ ಚಾರುಸ್ತನ ಭೋಗ ಬಾರಾಣಮನ್ಮಧ್ಯವಲ್ಲೀವಲ್ಲಿಛೇದೀಚಿ ಸುಲ್ಲಾಸ ಸಂದರ್ಶಿ ತಕಾರ ಸೌಂದರ್ಯ ರತ್ನಾಕರೆ ವಲ್ಲಕೀಭೃತ್ಕರೆ ಕಿಂಕರ ಶ್ರೀಕರೆ हेमकुम्भोपतमोत्तक्षोजभारावनं रे त्रिलोकावनं ्रे लसत्वृत्तगम्भीरनाभिसरिस्थिरशैवालशङ्काकरश्यामरोमावलिभूषणे मञ्जुसम्भाषणे चारुसिञ्चत्कटिसूत्रनिर्भत्सितानाङ्गलीलाधनुश्चिञ्जिनिडम्बरे दिव्यरत्नाम्बरे पद्मराघोल्लसन्मेकला भास्वरश्रोणीसोभाजितस्वर्णभृत्तले चन्द्रिकाशीतले विकसितनव किंसुकाताङ्ग्रदिव्या मानेंद्र कञ्चनश्चारुशोभापराभूतसिन्दूरसोनाय अस्तार्गले वैभवानर्गले श्यामले कोमलस्निग्धनीलोत्पलाधीतनाङ्गतु जंगालते चारु चारुलीलागते नम्रदिक्पालसीमन्ति कुन्तलस्निग्धनीलप्रभापुञ्जसञ्जातदुर्वाङ्कुरां शङ्कसारङ्गसंयोगरिङ्खानिकेन्दोज्ज्वलप्रोज्वले निर्मले देवदेवेश दैत्येश यक्षेश भूतेश वागीश कोणीश वाग्भीशकोटीरमाणिक्यसम्भृष्टबाला तपोदामलक्षाक्षारसारुण्यतारुण्यलक्ष्मीगृहीताङ्घ्रिपद्मद्वये अद्वये सुरचितनवरत्नपीठस्थे सुस्थिते शङ्खपद्मोदयापाश्रिते आश्रिते दुर्गवटुक्षेत्रपालैरुते मत्तमातङ्गकन्यासमूहान्विते मञ्जुला मेनकाद्यङ्गनामानिते भैरवष्टभीव्रेष्टिते देविवामादिभिः शक्तिभिस्संस्मृते लक्ष्यादिशक्त्यैष्ठिकै सेविते भैरवीसंवृते पञ्चबाणेन रत्ये च संभाविते मातृकामण्डलैर्मण्डिते यक्षगन्धर्वसिद्धाङ्गनामण्डतैर्लक्ष्यते प्रीतिशक्त्यैवसन्तेन चानन्दिते भक्तिभाजां परांश्रेयकल्पसे छन्दसा मोजसे भ्राजसे योगिनां मानसे ध्यायसे गीतविद्यानुयोगतृतृष्णेन कृष्णेन संपूज्यसे भक्तिमेचैतसा वेदसा स्तोयसे विश्वहृद्येन वाद्येन विद्याधरैर्ग्रीयसे सर्वसौभाग्यवाञ्छावतीभिर्वीदिसुराणां समाराध्यसे सर्वविद्याविशेषान्विते चाटुगाधा समुच्चारणं कण्ठमुल्लोलसद्वार्णरेखान्वितं कोमले श्यामलोद्धारपक्षद्वयं तुण्डसोभातिदूरीभवत् किं सुखाभं सुखं लालयन्ति परिक्रीडसे पाणिपद्मद्वये नारधेनाक्षमाला गुणं स्फाटिकं ज्ञानसारात्मकं पुस्तकं विव्रतीयेन सञ्चित्स्यसे तस्य वक्त्रान्तराद्गद्यपद्यात्मिके भारती निस्सरेत् येन वत्त्वं सनादकृतिर्भवेसे तस्य वस्य भवन्ति स्त्रियाः पुरुषासोऽपि लक्ष्मीसहस्त्री परिक्रीडते तस्य लीलासरोवारिधिस्तस्य केलीवनं नन्दनं तस्य भद्रासनं भोतलं तस्य गिर्देवतां किङ्करी तस्य चक्षाक्षरी श्रीः स्वयं सर्वतीर्थात्मिके सर्वतन्त्रात्मिके सर्वयन्त्रात्मिके सर्वमन्त्रात्मिके सर्वपीठात्मिके सर्वतत्त्वात्मिके सर्वविद्यात्मिके सर्व योगात्मिके सर्व नादात्मिके सर्व शब्दात्मिके सर्व विश्वात्मिके सर्व दीक्षात्मिके सर्व मुद्रात्मिके सर्व सत्यआत्मिके सर्व वर्णात्मिके स्वरूपे जगन्मातृके हे जगन्मातृके पाहिमां पाहिमां देवी तुभ्यं नमो देवी तुभ्यं नमो देवी तुभ्यं नमः श्री मातृए नमः